सुदीर्घकालो यापितः अत्र भाषणं विना। अस्य भाषणात्मकचलचित्र स्थापन उद्देशः अन्वहं भाषणीयम् इति सोद्देशम् आरब्धः, किन्तु मध्ये दीर्घोऽयं विरामो जातः। तद्भवतु, इतः परं मा भवतु। साम्प्रतं कथामेकां वच्मि। सन्यासी एकः स्वशिष्येण ब्रह्मचारिणा ग्रामात् दूरे वन्यप्रदेशे काननस्य सीम्नि वसन् आसीत्। तत्र अनतिविशालं कुटीरमेकं निर्माय, विशालमेव न, अतिलघुं कुटीरं, द्विजनवसनपर्याप्तं कुटीरमेकं निर्माय तस्मिन् योगादि साधनानि, शास्त्रपठनानि च शिष्याय साधयन्नासीत् गुरुः। एकदा गुरुणा दूरे एकत्र गन्तव्यम् अभूत्। क्वचित् कस्मैचन राज्ञे वा राजपरिवारस्थेभ्यः पुत्रेभ्यो वा इतरेभ्यो जनेभ्यः दर्शनकक्षार्थं क्वचित् दूरस्था पुरी तेन सन्यासिना गन्तव्या अवर्तत। तदानीं सः प्रस्थानात् पूर्वं शिष्यमेवम् आदिदेश। अति साधारणं जीवनमावह। स्व आचारात् क्वचिन् मा विरम। अत्यधिकं धनं भोजनं वा मापेक्षस्व। अति स्वल्पवाञ्छाभिः जीवितुं प्रयतस्व। साधारणतया जीव। इत्येवं दत्तादेशः शिष्याय आशीर्वचनं च प्रदाय कुटीरात् प्रातिष्ठत। गते गुरौ सः शिष्यः केभ्यश्चन दिनेभ्यः भिक्षायाचनादिकं स्वधर्मम् आचरन् आसीत्। तस्य द्वे कौपीने अभूताम्। ये केवलं तस्य मर्माङ्ग आच्छादके अभूताम्। केवलं ते एव तस्य वाससि। एकस्यां क्षपायां तयोरेकं कौपीनं मूषकेन दष्टमभूत्। अतः पर्याप्तं त्वेकमेव आसीदिति कृत्वा सः परस्मिन् दिने अचिन्तयत्, नगरे भिक्षार्थं गमनकाले वयं कौपीनमपि याञ्छामहे इति। तत्र एकस्य परिचितस्य जनस्य
पुरतः स्थित्वा सः ममापेक्षितमेकं कौपीनं तद्दयया देहि भवान् इति अयाचत। यद्यपि त्यजन्ति न त्वेकमयाचितव्रतं महान्तः इत्येवमादिकं वचः पण्डितैरुक्तं, तथापि देहावरणं किमप्यपेक्षितमेव सर्वैः। तदर्थम् ईदृशी याचना न दोषाय इति कृत्वा स एवमयाचत। तद्गृहस्वामिनापि तद्दत्तं कौपीनं। केभ्यश्चन दिनेभ्यः परं तदपि द्वितीयं कौपीनं मूषिकदन्तासिभिः रन्ध्रान्वितं कृतम् इति कृत्वा सः पुनरपि अपरं कौपीनम् अयाचत। तद्धृत्वा आयम्य स्वकुटीरं सः एवमचिन्तयत्, अस्य मूषकबाधापनोदनाय एकः बिडालः अत्र पोषितव्यः। तेन रक्षितोऽस्मत् कौपीनद्वयं मूषिकमुखरुहबाधातः परिपालितं स्यात् इत्येवं सः विचिन्त्य बिडालमेकं नगरात् आनीय कुटीरे अवर्धयत। ततः गते काले बिडालस्य उचितभोजनपानव्यवस्थानिर्माणद्वारा तत्पोषणाय सः एवम् अपरम् उद्देशमचिन्तयत्, अस्य बिडालस्य स्वास्थ्यनिस्संशयता स्वास्थ्यहानिहननाय एकां गामत्र आनीय वर्धयामि इति विचिन्त्य मुख्य पत्तनात् शुक्लां गामेकां गाम् आनीय तामपि निवासे सः स्थापयामास। तदनन्तरं तस्याः गोः आतपवर्षणादि प्रकृतिकृतपीडाभ्यः रक्षणाय तत्र गोर्थकमेकम् आवासं तत्र निरमात्। तत्र निरमायि आवासः गवे। तदनन्तरम् अस्मिन् आवासे अपरामपि धेनुं वासयितुं प्रभवाम इति कृत्वा अपराञ्चैकां गां तत्र सः स्थापयान् चक्रे। तदनन्तरम् आभ्यां
द्वेपि इमे बहुक्षीरे वर्तेते ताभ्यां दुग्धं पयः वयं ग्रामे विक्रीणीमः इति निश्चित्य तद्दुग्धं ग्रामे सः विक्रेतुं प्रारब्धवान्। तत्र दुग्धविक्रयणात् सम्पादितं धनम् उपयुज्य अत्र रम्यं गृहमेकं निर्मास्यामि इति कृतनिश्चयः हर्म्यमेकं राजसदनसन्निभमेकं तत्र सः अकरोत्। तदनन्तरं गते काले सः महान् धनिकश्च जातः। धनागमन आनुषङ्गिकफलरूपेण काचित् भार्या तेन सम्पादिता। भार्या च युवती सुन्दरी काचिन्नारी परिणता। तया साकं सः द्वौ पुत्रौ च प्राप। तौ पोषयन् सः अतीव तुष्टः सुखी च जीवन् आसीत्। बहूनि संवत्सराणि एवं गतानि, येषु सः सम्पूर्णतया गुरोरुक्तीः व्यस्मर्षीत्। तदनन्तरम् एकस्मिन् दिने बहुवर्षानन्तरं स्वशिष्यस्य शिष्यवत्सलश्चाचार्यः सः आचार्यः वपुषि किञ्चित् जीर्णः, किञ्चित् गतबलः, लुप्तबलः, वर्धितवार्धक्यः तत्र आयम्य पुरा यत्र तत्कुटीरम् अदर्शि प्रतिदिनं तस्मिन् स्थाने इदानीं कस्यचिद् राज्ञः राज्ञः प्रासादः अवलोकितः। तान् दृष्ट्वा विस्मयापन्नः सः तद्राजसदनस्य आरामे वृत्तिकारं कञ्चन दीनं पुरुषमाहूय, अत्र मम शिष्यः वसन् आसीत् यदाहं पुरान्तरमगमं। किं कोऽपि धनिकः मूर्खः तम् अस्मात् प्रदेशात् निष्कास्य अत्र स्वसदनं निरमात् इति प्राकल्पयत् इति अपृच्छत्। सः उपवनकर्मकरः दीर्घं विचिन्त्य, चिरं विचिन्त्य तस्य प्रश्नस्य तथ्यम् उत्तरमदात्। स्वामिन्, यः शिष्यः अत्र भवद्गमनानन्तरम् अवशिष्टो अभूत्, स एव इदानीं लक्ष्मी कटाक्षपात्रो जातः। लक्ष्म्याः
लक्ष्म्याः पदमत्र अकारी तत्प्रासादे तज्जीवने च लक्ष्म्याः अवतारः लक्ष्म्या अवतारः सम्पूर्णतया समकार्यत लक्ष्म्या अनुग्रहादिदानीं सः महान् धनिकः स एव अत्र कृतवासो विद्यते इति। तत्र कर्मकरपद्धतिद्वारा आयति वार्ता सद्यः शिष्यस्य कर्णपथं प्राप्ता। तच्छ्रुत्वा चकितशिष्यः तत्क्षणे जातस्मृतिः सद्रुतम् आधाव्य गुरोः पादे अपतत्। पतित्वा आत्मानं क्षन्तुं सः प्रार्थयत्।